शाय नमः ॐ सरस्वत्यै नमः ॐ गुरुभ्यो नमः ॐ गुरुदत्तात्रेयाय नमः दत्तात्रेयम् आत्मनं वरदं भक्तवत्सलं प्रसन्नार्तिहरं वन्दे स्मतृगामी स नोवत् दीनबन्धुं कृपासिन्धुं सिन्धुं सर्वकारणकारणम् सर्वरक्षाकरं वन्दे स्मतृगामि सनोवतु शरणागत दीनार्तपरित्राणपारायणं नारायणं विभुं वन्दे स्मतृगामि सनोवतु सर्वानार्तहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामि सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रथं वन्दे स्मतृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसाः तपप्रशमनं वन्दे स्मतृगामि सनोवतु सर्वरोगप्रशमनं सर्वपीडनिवारणं विपदुद्धरणं वन्दे स्मतृगामि सनोवतु जन्मसंसारबन्धुनुं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मतृगामि सनोवत् जयलाभयशः कामधातृतस्य यः स्थवं भोगमोक्षप्रदस्य मं प्रप्रटेतु सुक्रीतु भवेत् ॐ गणेशाय नमः ॐ सरस्वत्यै नमः ॐ गुरुभ्यों नमः ॐ गुरुदत्तात्रेयाय नमः त्रेयं आत्मनं वरदं भक्तवत्सलं प्रसन्नार्तिहरं वन्दे स्मदृगामी सनोवत् दीनबन्धुं कृपा सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामी सनोवतु शरणागत दीनार्तपरित्राणपारायणम् नारायणं विभुं वन्दे स्मतृगामि सनोवत् सर्वानार्तहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामि सनोवत् ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रथं वन्दे स्मतृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसाः तपप्रशमनं वन्दे स्मतृगामि सनोवतु सर्वरोगप्रशमनं सर्वपीडनिवारणं विपदुद्धरणं वन्दे स्मतृगामि सनोवतु जन्मसंसारबन्धुनुं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मतृगामि सनोवत् जयलाभयशः कामधातु तस्य यः स्थवं भोगमोक्षप्रदस्य मम प्रप्रटेतु सुक्रीतु भवेत् ॐ गणेशाय नमः ॐ सरस्वत्यै नमः ॐ गुरुभ्यों नमः ॐ गुरुदत्तात्रेयाय नमः दत्तात्रेयम् आत्मनं वरदं भक्तवत्सलं प्रसन्नार्तिहरं वन्दे स्मतृगामी सनोवत् दीनबन्धुं कृपासिन्धुं सर्वकारणकारणम् सर्वरक्षाकरं वन्दे स्मतृगामि सनोवतु शरणागत दीनार्तपरित्राणपारायणं नारायणं विभुं वन्दे स्मतृगामि सनोवतु सर्वानार्थहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामि सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रथं वन्दे स्मतृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसाः तपप्रशमनं वन्दे स्मतृगामि सनोवतु सर्वरोगप्रशमनं सर्वपीडनिवारणं विपदुद्धरणं वन्दे स्मतृगामि सनोवतु जन्मसंसारबन्धुनुं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मतृगामि सनोवत् जयलाभयशः कामधातृतस्य यः स्थवं भोगमोक्षप्रदस्य मं प्रप्रटेतु सुक्रीतु भवेत् ॐ गणेशाय नमः ॐ सरस्वत्यै नमः ॐ गुरुभ्यो नमः ॐ गुरुदत्तात्रेयाय नमः दत्तात्रेयं आत्मनं वरदं भक्तवत्सलं प्रसन्नार्तिहरं वन्दे स्मदृगामी सनोवत् दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामि स्मदृगामी सनोवत् शरणागतदीनार्तपरित्राणपारायणम् नारायणं विभुं वन्दे स्मतृगामि सनोवतु सर्वानार्तहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामि सनोवत् ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रथं वन्दे स्मतृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसाः तपप्रशमनं वन्दे स्मतृगामि सनोवतु सर्वरोगप्रशमनं सर्वपीडनिवारणं विपदुद्धरणं वन्दे स्मतृगामि सनोवतु जन्मसंसारबन्धुनुं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मतृगामि सनुवत् जयलाभयशः कामधातु तस्य यः स्थवम् भोगमोक्षप्रदस्य प्रप्रटेतु सुक्रीतु भवेत् ॐ गणेशाय नमः ॐ सरस्वत्यै नमः ॐ गुरुभ्यो नमः ॐ गुरुदत्तात्रेयाय नमः दत्तात्रेयं आत्मनं वरदं भक्तवत्सलं प्रसन्नार्तिहरं वन्दे स्मतृगामी सनोवत् दीनबन्धुं कृपासिन्धुं सिन्धुं सर्वकारणकारणम् सर्वरक्षाकरं वन्दे स्मतृगामि सनोवतु शरणागत दीनार्तपरित्राणपारायणं नारायणं विभुं वन्दे स्मतृगामि सनोवतु सर्वानार्तहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामि सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रथं वन्दे स्मतृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसाः तपप्रशमनं वन्दे स्मत्रगामि सनोवतु सर्वरोगप्रशमनं सर्वपीडनिवारणं विपदुद्धरणं वन्दे स्मत्रगामि सनोवतु जन्मसंसारबन्धुनुं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मतृगामि सनुवत् जयलाभयशः कामधातु तस्य यः स्थवं भोगमोक्षप्रदस्य मं प्रटेतु सुक्रीतु भवेत् ॐ गणेशाय नमः ॐ सरस्वत्यै नमः ॐ गुरुभ्यों नमः ॐ गुरुदत्तात्रेयाय नमः दत्तात्रेयम् आत्मनं वरदं भक्तवत्सलं प्रसन्नार्तिहरं वन्दे स्मतृगामी सनोवत् दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मदृगामी सनोवतु शरणागत दीनार्तपरित्राणपारायणम् नारायणं विभुं वन्दे स्मतृगामि सनोवतु सर्वानार्तहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामि सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रथं वन्दे स्मृतृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसाः तपप्रशमनं वन्दे स्मतृगामि सनोवतु सर्वरोगप्रशमनं सर्वपीडनिवारणं विपदुद्धरणं वन्दे स्मतृगामि सनोवतु जन्मसंसारबन्धुनुं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मतृगामि सनोवत् जयलाभयः कामधातृतस्य यः स्थवं भोगमोक्षप्रदस्य मं प्रप्रटेतु सुक्रीतु भवेत् ॐ गणेशाय नमः ॐ सरस्वत्यै नमः ॐ गुरुभ्यों नमः ॐ गुरुदत्तात्रेयाय नमः दत्तात्रेयं आत्मनं वरदं भक्तवत्सलं प्रसन्नार्तिहरं वन्दे स्मदृगामी सनोवत् दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मदृगामी सनोवत् शरणागत दीनार्तपरित्राणपारायणम् नारायणं विभुं वन्दे स्मतृगामि सनोवतु सर्वानार्तहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामि सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रथं वन्दे स्मतृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसाः तपप्रशमनं वन्दे स्मतृगामि सनोवतु सर्वरोगप्रशमनं सर्वपीडनिवारणं विपदुद्धरणं वन्दे स्मतृगामि सनोवतु जन्मसंसारबन्धुनुं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मतृगामि सनोवत् जयलाभयशः कामधातु भोगमोक्षप्रदस्यमं यः स्थवं भोगमोक्षप्रदस्य मं प्रप्रटेतु सुक्रीतु भवेत् ॐ गणेशाय नमः ॐ सरस्वत्यै नमः ॐ गुरुभ्यों नमः ॐ गुरुदत्तात्रेयाय नमः दत्तात्रेयं महात्मनं वरदं भक्तवत्सलं प्रसन्नार्तिहरं वन्दे स्मदृगामी सनोवत् दीनबन्धुं कृपा सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामि सनोवतु शरणागत दीनार्तपरित्राणपारायणम् नारायणं विभुं वन्दे स्मतृगामि सनोवतु सर्वानार्तहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामि सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रथं वन्दे स्मतृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसाः तपप्रशमनं वन्दे स्मतृगामि सनोवतु सर्वरोगप्रशमनं सर्वपीडनिवारणं विपदुद्धरणं वन्दे स्मतृगामि सनोवतु जन्मसंसारबन्धुनुं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मतृगामि सनुवत् जयलाभयशः कामधातु तस्य यः स्थवं भोगमोक्षप्रदस्य मम प्रप्रटेतु सुक्रीतु भवेत् ॐ गणेशाय नमः ॐ सरस्वत्यै नमः ॐ गुरुभ्यों नमः ॐ गुरुदत्तात्रेयाय नमः दत्तात्रेयं आत्मनं वरदं भक्तवत्सलं प्रसन्नार्तिहरं वन्दे स्मतृगामी सनोवतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामि सनोवतु शरणागत दीनार्तपरित्राणपारायणम् नारायणं विभुं वन्दे स्मतृगामि सनोवतु सर्वानार्तहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामि सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रथं वन्दे स्मृतृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसाः तपप्रशमनं वन्दे स्मतृगामि सनोवतु सर्वरोगप्रशमनं सर्वपीडनिवारणं विपदुद्धरणं वन्दे स्मतृगामि सनोवतु जन्मसंसारबन्धुनुं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मतृगामि सनोवत् जयलाभयशः कामधातृतस्य यः स्थवं भोगमोक्षप्रदस्य मं प्रप्रटेतु सुक्रीतु भवेत् ॐ गणेशाय नमः ॐ सरस्वत्यै नमः ॐ गुरुभ्यों नमः ॐ गुरुदत्तात्रेयाय नमः ेयं महात्मनं वरधं भक्तवत्सलं प्रसन्नार्तिहरं वन्दे स्मदृगामी सनोवत् दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मदृगामी सनोवत् शरणागतदीनार्तपरित्राणपारायणम् नारायणं विभुं वन्दे स्मतृगामि सनोवतु सर्वानार्तहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामि सनोवत् ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् तत्थापीष्टप्रथं वन्दे स्मृतृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसाः तपप्रशमनं वन्दे स्मतृगामि सनोवतु सर्वरोगप्रशमनं सर्वपीडनिवारणं विपदुद्धरणं वन्दे स्मतृगामि सनोवतु जन्मसंसारबन्धुनुं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मतृगामि सनोवत् जयलाभयः कामधातृतस्य यः स्थवं भोगमोक्षप्रदस्य मं प्रप्रटेतु सुक्रीतु भवेत् ॐ गणेशाय नमः ॐ सरस्वत्यै नमः ॐ गुरुभ्यो नमः ॐ गुरुदत्तात्रेयाय नमः दत्तात्रेयं महात्मनं वरधं भक्तवत्सलं प्रसन्नार्तिहरं वन्दे स्मदृगामी सनोवत् दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामि सनोवतु शरणागत दीनार्तपरित्राणपारायणम् नारायणं विभुं वन्दे स्मतृगामि सनोवतु सर्वानार्तहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामि सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रथं वन्दे स्मतृगामि सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसाः तपप्रशमनं वन्दे स्मतृगामि सनोवतु सर्वरोगप्रशमनं सर्वपीडनिवारणं विपदुद्धरणं वन्दे स्मतृगामि सनोवतु जन्मसंसारबन्धुनुं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मतृगामि सनोवत् जयलावयशः कामधातु तस्य यः स्थवं भोगमोक्षप्रदस्य मम प्रप्रटेतु सुक्रीतु भवेत्